वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। आचमनम्। अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। सङ्कल्पः। अद्य तिथौ श्रीमाणिक्यप्रभुप्रीतिद्वारा मम समस्तमङ्गलावाप्त्यर्थं सकलसन्मनोवाञ्छासिद्ध्यर्थं श्रीमाणिक्यप्रभुकृपाप्रसादसिद्ध्यर्थं श्रीमनोहरमुनिवर्यविरचित ध्यानावाहनादिषोडशोपचारपूजनं करिष्ये। ध्यानम्। श्रीयोगिपुङ्गवसुरावलिपूजिताङ्घ्रिं मायान्धकारपरिभेदनतिग्मरश्मिं ध्यायेत्रयीमयमचिन्त्यमहानुभावं ज्ञेयं सतां मणिगुरुप्रभुराजमौलिम्। मन्दस्मिताननमनिन्दितसुन्दराङ्गं वन्दारुकल्पवनमादृतमानुषाङ्गं वृन्दारकालिपरिवेष्टितमिन्दिरेशं वन्दे मणीन्द्रगुरुनामकमाद्यतेजः। योगासनस्थं घनचित्प्रकाशं भोगादिभक्तेप्सितकामधेनुं वागादिविद्याकृतिमादिदेवं सौगुण्यवार्धिं शरणं व्रजामि। चिन्मुद्राञ्चितहस्तयुग्ममतुलं सन्मार्गदं सेवतां जन्मादिप्रविदूरवीक्षणलवं तन्मात्रलक्ष्यं सदा मन्मस्तान्तरदिव्यपद्मगलितं चिन्मात्रगम्यं सदा हृन्मायाविनिवृत्तयेऽत्र सततं वीक्षामि सम्भावितम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। ध्यायामि ध्यानम्। आवाहनम्। आवाहयामीह जगन्निवास देवादिदेवाच्युतमाणिकेन्द्र को वास्ति नेता नत सन्ततीनां भुवि त्वदन्यः परमं पदं त्वम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। आवाहयामि। आसनम्। श्रीरत्नसिंहासनमेतदीश भूरत्नतुभ्यं प्रददामि विष्णो गुरुत्रयाकारपुरत्रयेश कुरु त्रिलोकीरमणैनमार्यम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। आसनं समर्पयामि। पाद्यम्। पाद्यं ददामि नतसन्ततिभागधेय वेद्याय वेद्यवचसा मणिदेशिकेन्द्र आद्याय सर्वजगतान्निजभक्तलोका स्वाद्यं मया शुचिसमाहृतमच्छमम्बू। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। पादयोः पाद्यं समर्पयामि। अर्घ्यम्। उशीरमल्लीकुसुमादिदिव्य सुवासनावासितमर्घ्यवारी प्रदीयते हस्तसरोजयुग्मे। प्रसारयाम्यद्य गुरो मणीन्द्र। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। हस्तयोः अर्घ्यं समर्पयामि। आचमनीयम् सौवर्णपात्रे सलिलं मयेदं समाहृतं भक्तिवशाद्विशुद्धम् श्रीशर्कराद्यैरभिमिश्रितं च भूचक्रनाथाचमनं कुरुष्व। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। मुखे आचमनीयं समर्पयामि। पञ्चामृतस्नानम् पञ्चामृतैरीश गुरो मणीन्द्र सिञ्चामि ते दिव्यमनोहराङ्गम् पञ्चाननस्त्वन्ननुवैरिहस्तीट् पञ्चत्वकृत्ये मणिदेशिकेन्द्र। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। पयादिपञ्चामृतस्नानं समर्पयामि। शुद्धोदकस्नानम् श्रीगङ्गायमुनादिदिव्यतटिनी सिन्धूत्तमाद्याहृतैः शुद्धाम्भोभिरिहातनुष्वमहितस्नानं मदिष्टाप्तये। यत्स्नानाम्बुभिरेव भूर्यघमहो धन्यं स्वयं मन्यते स्वात्मानं हरिशम्भुकञ्जरुहभूमूर्ते मणिर्देशिक। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। स्नानं समर्पयामि। वस्त्रार्पणम् पीताम्बरद्वन्द्वमिदं महेशा नीतं लसद्धाटकतन्तुक्लृप्तं समञ्चितं भोपरिधत्स्वयोगिन् उतोत्तरीयं च परं विधेहि। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। वस्त्रयुग्मं समर्पयामि। गन्धं कर्पूरकालागरुमुख्यगन्धैः घनं मया चन्दनमेतदार्य लिप्तन्तवाङ्गे विनिवारणाय मम प्रकृत्या विनिलेपनस्य। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। गन्धान् धारयामि। पुष्पार्चनम् श्रीमालती जातिसरोजमल्ली प्रवालबिल्वातसिकासुमानि समर्पयामीह मणीष दिव्यान् उताक्षतान् मौक्तिकमालिकाश्च। ॐ भक्तकार्यकल्पद्रुमाय नमः। ॐ गुरुसार्वभौमाय नमः। ॐ श्रीमद्राजाधिराजाय नमः। ॐ योगिमहाराजाय नमः। ॐ त्रिभुवनानन्दाय नमः। ॐ अद्वैताय नमः। ॐ अभेदाय नमः। ॐ निरञ्जनाय नमः। ॐ निर्गुणाय नमः। ॐ निरालम्बाय नमः। ॐ परिपूर्णाय नमः। ॐ सदोदिताय नमः। ॐ सकलमतस्थापिताय नमः। ॐ सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। पुष्पाक्षतान् समर्पयामि। धूपम् श्रीमद्दशाङ्गाञ्चितधूपमेनं सगोघृतं चन्दनवह्निक्लृप्तं गृहाणमाणिक्यविभो ददामि। स्पृहास्तु तेऽत्र स्पृहधीरधीश। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। धूपमाघ्रापयामि। दीपम् नमस्त्रिलोकान्धकनाशनाय वैश्वानरेणार्चितदीपमेनं गृहाणभक्त्या विनिवेशितं च सुगोघृतेनाश्रुतिवर्तियुक्तम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। एकार्तिक्यदीपं दर्शयामि। नैवेद्यं नानाभक्ष्यैश्च भोज्यैश्च रसैः षड्भिः समन्वितं नैवेद्यं गृह्यतां देव प्रसीद माणिकेश्वर। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। नैवेद्यं समर्पयामि। ताम्बूलसमर्पणम् एलालवङ्गकर्पूर पूगीफलसमायुतं नागवल्लीदलैर्युक्तं ताम्बूलं स्वीकुरु प्रभो। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। पूगीफलताम्बूलं समर्पयामि। फलसमर्पणम् इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सुफलावाप्तिर्भवेज्जन्मनि जन्मनि। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। फलानि समर्पयामि। दक्षिणार्पणम् हिरण्यगर्भगर्भस्थं कार्तस्वरविनिर्मितं कुसुमानां च यद्दिव्यं मणीन्द्रप्रतिगृह्यताम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। सुवर्णपुष्पदक्षिणां समर्पयामि। मङ्गलनीराजनं महान्धकारसम्मग्रं मां समुद्धर तेजसा त्रैलोक्यामुज्ज्वलं दीप्यम् आर्तिक्यं प्रतिगृह्यताम्। श्री सद्गुरुमाणिक्यप्रभुमहाराजाय नमः। मङ्गलमहानीराजनदीपं दर्शयामि। जय देव जय देव जय जय गुरुराया जय जय गुरुराया काया मायातीता पूर्ण तुताराया जय देव तत्पद तुची श्री गुरु नामे आलासी त्वं पद तुची सखया शिष्य झालासी जय देव जय देव जय देव जय देव जय जय गुरुराया जय जय गुरुराया काया मायातीता पूर्ण तुताराया जय देव जय देव। कार्यमाणिक नाम भिजवोनी वात कारण श्री गुरु नामे उजळली ज्योत जय देव जय देव जय देव जय देव जय जय गुरुराया जय। मन्त्रपुष्पाञ्जलिः। आरामकुसुमैर्युक्तम् अक्षतैश्च समन्वितम्। मन्त्रपुष्पाञ्जलिं देव गृह्यतां मणिदेशिक। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। नमस्काराः। ॐ दत्तात्रेयाय विद्महे योगिराजाय धीमहि तन्नो माणिकः प्रचोदयात्। श्रीसद्गुरुमाणिक्यप्रभुमहाराजाय नमः। नमस्कारान् समर्पयामि। कर्मार्पणम्। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महागुरो। यत्पूजितं मया देव परिपूर्णं तदस्तु मे। अनेन मया कृतपूजनेन भगवान् सर्वात्मकः श्रीसद्गुरुमाणिक्यप्रभुमहाराजः प्रीयताम्। प्रीतो वरदो भवतु। प्रार्थना। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीभक्तकार्यकल्पद्रुमगुरुसार्वभौम श्रीमद्राजाधिराजयोगिमहाराज त्रिभुवनानन्द अद्वैत अभेद निरञ्जन निर्गुण निरालम्ब परिपूर्ण सदोदित सकलमत स्थापित श्री सद्गुरु माणिक प्रभु महाराज की जय।